नमः प्रमञ्चधन्वनस्तमभयोरार्तयोर्जाम् राष्ट्रते हस्तैषवत्पराधा भगवता अवतत्यधनस्तवं सहस्राक्षशते शुभे निशीर्यकल्याणां मुखाशवारस्वमनाभवा विद्यन्धनस्तवर्धिनाभिषल्यो बालभागम्वता अनेसन्नस्येषव आभरस्य सङ्गते याते हेतुर्मे धृष्टमहस्ते बभूवते धनः तयात्मान् विश्वतस्तमयक्ष्मया परिभुजा नमस्ते अत्वायुधायानाथकाय भृष्णवे सुभाभ्यावचते नमो बाहुभ्यान्तवधन्वने हरिते धनुना हेतरत्नानुनक्तविश्वतः अथो जैषधस्तवारे अस्मिन्निधे हितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्राग्नौ याप्से ओषधीषु रुद्रो विश्वाभुवना निवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमहितं वाचा मृत्योर्मर्त्याय हन्तवे तान् यज्ञस्य मायजातर्वाणव यजामहे मृत्यवे स्वाहा प्राणानां गन्धर्वरुद्रोमाविशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि अग्ना विष्णोतजोषते मावर्धन्तु वाङ्गिरः दुम्नेर्वाजेभ्यागतम् यदा देवोर्मनुर्यज्ञनेर्बहस्पतिर्धामदानुशकुंसयद्विश्वे देव सोक्तवादप्रभुविमातर्मामाहिंसेर्मधुवनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतेन देवेभ्यः वातमुद्यातुं विश्वसेन्यां मनुष्येभ्यः सम्मा देवा वन्दशोभाये पितरो न मदन्तु मदन्तो ओम शान्तिः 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 तच्छ्यो रावणेमहे वातयज्ञपतये दैवे स्वस्तिर्नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्यगातभेद्यं षण्णास्तु द्विपदे षण्चतुष्पदे ओम शान्तिः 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 ब्रह्मद्वारान्तराधर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामेवोपत्वये श्रियम् गन्धाभिषेको अस्तु। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ओम शान्तिः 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 हरिः ओम।
धर्मार्थकाममोक्षचतुर्विधपुरुषार्थसिद्ध्यर्थं महामृत्युञ्जय स्वामिनः परिपूर्ण अनुग्रह प्रसाद सिद्धि द्वारा अपमृत्युदोष परिहार द्वारा मृत्युंजय स्वामी अनुग्रह प्रसाद सिद्ध्यर्थम अभिषेकाख्यं कर्म करिष्ये। ओम आदौ निर्विघ्नेन समाप्त्यर्थं महागणपति ध्यानं करिष्ये। ओम गणानां द्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनुशृण्वन्नोदभिषेकसादनं श्रीमहागणाधिपतये नमः। ओम आप्यायस्य समेत देविश्वरस्वामवृष्टियं भवावाजस्य संगते क्षीरेण स्नापयामि। ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवतो दैषवे नमः। नमस्ते अच्युतन्मने बाहुभ्यां कृते नमः। या देषु शिवतमाशवं मधोवते धनः शिवाशव्यायातमतया नर्द्रमतया यातेर्दुशिवातनोरघोरापापकाशिने तया सर्वाषन्तमया गरिषन्ताभिताकशीः यामिषं गरिषन्तहस्ते बिभर्षस्तवे शिवाङ्गरत्रिताङ्गुरमाहिगुंसे पुरुषं जगते शिवेन वचसा त्वागर्षाच्चावदांसे तथा सर्वमिज्जगदेष्मकं सुमनासते अध्यवोचितभिवक्ता प्रथमो दैव्योऽभिषगे अहेगस्य सर्वान् जम्भयन् सर्वाश्रयातु धान्यः असौ यस्ताम्रार्णवतबद्धुस्य मङ्गलः एते मागं रुद्राभिदोदिक्षसदा सहस्रशो वै सागं भेदयेमहे अतव्योऽवतर्पतनेरग्रीवाभिलोहितः उतैनं गोपातिसन्नदहार्यः उतैनं विश्वाभूतान्तदष्टामृतयातनः नमोऽस्तमेरग्रीवायतः प्राक्षाय मेषुजे अथो जयस्तुतत्मानहन्तेभ्यो करन्नमः प्रमञ्चधन्वरस्तमभयोरार्तयोर्जाम् राष्ट्रते हस्तैषवपराधा भगवता अवतत्यधनस्तवं सहस्राक्षशते शुधे निशीर्यकल्याणां महाशिवानस्वमनाभवा विद्यन्धनस्तवर्धिनाभिषल्यो भानुभागम्वता अनेशन्नस्यैषव आभरस्य सङ्गते याते हेतुर्मे धृतमहस्ते बभूवते धनः तयात्मान् विश्वतस्तमयक्ष्मया परिभुजा नमस्ते अत्रायुधायानाथदाय भुष्णवे शुभाभ्यामचते नमो बाहुभ्यां तव धन्वने परिते धनुना हेतरत्नानुलक्ष्मविश्वतः अथो जयशुधिस्तवारे अस्मिन्निधेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्राग्नौ याप्से ओषधीषु रुद्रो विश्वाभुवना निवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमहितं वाचा मृत्योर्मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानव यजामहे मृत्यवे स्वाहा प्राणानां गन्धर्वरुद्रोमाविशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि। अग्ना विष्णोदजोषते मावर्धन्तु वाङ्गिरः दुम्नेर्वाजेभ्रागतम् यदा देवहोर्मनुर्यज्ञनेर्बहस्पतिरक्षामदानुषकुंसद्विश्वे देव सोऽक्तवाचपृथिविमातर्मामाहिगुंसेर्मधुवनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतेन देवेभ्यः वातमुद्यातुं विश्वसेन्यां मनुष्येभ्यः सम्मा देवा वन्दशोभाये पितरो न मदन्तु स्वा मदन्तो ओम शान्तिः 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 तच्छयो रावणेमहे वातयज्ञपतये दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्यगातभेद्यं षण्णास्तुद्युपदे षण्चतुष्पदे ओम शान्तिः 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 गन्धद्वारान्तराधर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामेवोपह्वये श्रियम् गन्धाभिषेको अस्तु। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ओम शान्तिः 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 हरिः ओम्।
धर्मार्थकाममोक्षचतुर्विधपुरुषार्थसिद्ध्यर्थं महामृत्युञ्जय स्वामिनः परिपूर्ण अनुग्रह प्रसाद सिद्धि द्वारा अपमृत्युदोष परिहार द्वारा मृत्युंजय स्वामी अनुग्रह प्रसाद सिद्ध्यर्थम अभिषेकाख्यं कर्म करिष्ये। ओम आदौ निर्विघ्ने व्रतमाप्त्यर्थं महागणपति ध्यानं करिष्ये। ओम गणानां द्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तरं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनुशृण्वन्नोदनसेदसादनं श्रीमहागणाधिपतये नमः। ओम आप्यायस्य समेत विश्वतस्वामवृष्टियं भवाराजस्य संगते क्षीरेण स्नापयामि। ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवतो दैशवे नमः। नमस्ते अच्युतन्मने बाहुभ्यां कृते नमः। या देशु शिवतमाशुभं मधोवते धनः शिवाशव्यायातमतयानवर्गमतया यातेर्दुशिवातनोरघोरापापकाशिने तयानुसन्वासन्तमया गरिषन्ताभिताकशीः यामिषं गरिषन्तहस्ते बिभर्षस्तवे शिवाङ्गरत्रिताङ्गुरमाहिगुंसे पुरुषं जगते शिवेन वचसा प्रागर्षाच्चावदांसे तथा सर्वमिज्जगदेक्ष्मकं सुमनासते अध्यवोचितभिवक्ता प्रथमो दैव्योऽभिषगे अहेगस्य सर्वान् जम्भयन् सर्वाश्रयातु धान्यः असौ यस्ताम्रार्णवतबभ्रुस्य मङ्गलः वेते मागं रुद्राभिदोदिक्षसदा सहस्रशो वैशाखं हेरयेमहे अतव्योऽवतर्पुत्रेणग्रीवाभिलोहितः उतैनं गोपादसन्नदहार्यः उतैनं विश्वाभूतान्तदष्टोमुदयातनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेषुजे अथो जयस्तुतत्मानहन्तेभ्यो करन्नमः प्रमञ्चधन्वरस्तमभयोरार्तयोर्जां यास्यते हस्तैषवपराधा भगवता अवतत्यधनस्त्वं सहस्राक्षशते शुधे निशीर्यशल्यानां महाशिवारस्वमनाभवा विद्यन्धनस्तवर्धिनाभिषल्यो बालभागं वदा अनेशन्नस्येषवाभरस्य संगते याते हेतुर्मे धृतमहस्ते बभूवते धनः तयात्मान् विश्वतस्तमयक्ष्मया परिभुजा नमस्ते अत्वायुधायानाथकाय भुष्णवे शुभाभ्यावचते नमो बाहुभ्यां तव धन्वने हरिते धनुना हेतुरत्नानुलक्ष्य विश्वतः अथो जयशुधिस्तवारे अस्मिन्निधेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्राग्नौ याप्सयोषधीशयो रुद्रो विश्वाभुवना निवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमहितं वाचा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् यजामहे मृत्यवे स्वाहा प्राणानां गन्धर्वरुद्रोमाविशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि अग्ना विष्णोतजोषते मावर्धन्तु वाङ्गिरः दुम्नेर्वाजेभ्रागतं यदा देवहोर्मनुर्यज्ञनेर्बहस्पतिरक्षामदानुशकुंसद्विश्वे देव सोक्तवादप्रथिविमातर्मामाहिगुंसेर्मधुवदिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतेन देवेभ्यः वातमुद्यातुं दक्षोषेण्यां मनुष्येभ्यस्तम्मा देवा वन्दशोभाये पितरो न मदन्तु स्वा मदन्तो ओम शान्तिः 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 पच्छयो रावणेमहे वातयज्ञपतये दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्यगातभेद्यं शन्नास्तु द्विपदे शञ्चतुष्पदे ओम शान्तिः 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 ब्रह्मद्वारान्तराधर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामेवोपत्वये श्रियम् गन्धाभिषेको अस्तु। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ओम शान्तिः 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 हरिः ओम्।
धर्मार्थकाममोक्षचतुर्विधपुरुषार्थसिद्ध्यर्थं महामृत्युञ्जय स्वामिनः परिपूर्ण अनुग्रह प्रसाद सिद्धि द्वारा अपमृत्युदोष परिहार द्वारा मृत्युंजय स्वामी अनुग्रह प्रसाद सिद्ध्यर्थम अभिषेकाख्यं कर्म करिष्ये। ओम आदौ निर्विघ्नेन प्रथमाप्त्यर्थं महागणपति ध्यानं करिष्ये। ओम गणानां द्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनुशृण्वन्नोदनसेन सादनं श्री महागणाधिपतये नमः। ओम आप्यायस्य समेत देविश्वरस्यामवृष्टियं भवावाजस्य संगते क्षीरेण स्नापयामि। ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवतो दैशवे नमः। नमस्ते अच्युतन्मने बाहुभ्यां कृते नमः। या देशु शिवतमाशुवं मधोवते धनः शिवाशव्यायातमतया नर्द्रमतया यातेर्दुशिवातनोरघोरापापकाशिने तया सर्वाषन्तमया गृहन्ताभितागशीः यामिषङ्गरिषन्दहस्ते बिभर्षस्तवे शिवाङ्गरत्रिताङ्गुरमाहिगं से पुरुषं जगते शिवेन वचसा त्वागरुषाच्चावदांसे तथा सर्वमिज्जगदेष्मकं सुमनासते अध्यवोचितभिवक्ता प्रथमो दैव्योऽभिषगे अहेगस्य सर्वान् जम्भयन् सर्वाश्रयातु धान्यः असौ यस्ताम्रार्णवतबभ्रुस्य मङ्गलः एते मागं रुद्राभिदोदिक्षसदा सहस्रशो वै सागं भेदयेमहे अतव्योऽवितर्पतनैरग्रीवोऽविलोहितः उतैनं गोपातिसन्नदहार्यः उतैनं विश्वाभूतान्तदष्टोमुदयातनः नमोऽस्तमेनग्रीवायतः स्वाक्षाय मेषुजे अथो जयस्तुतत्मानाहन्तेभ्यो करन्नमः प्रमञ्चधन्वरस्तमभयोरार्तयोर्जाम् राष्ट्रते हस्तैषवपराधा भगवता अवतत्यधनस्तवं सहस्राक्षशते शुधे निशीर्यकल्याणां महाशिवारस्वमनाभवा विद्यन्धनस्तवर्धिनाभिषल्यो भानुभागं वदा अनेशन्नस्यैषव आभरस्य सङ्गते याते हेतुर्मे धृतमहस्ते बभूवते धनः तयात्मान् विश्वतस्तमयक्ष्मया परिभुजा नमस्ते अत्रायुधायानाथदाय भुष्णवे शुभाभ्यामचते नमो बाहुभ्यां तव धन्वने परिते धनुना हेतरत्नानुलक्ष्य विश्वतः अथो जयशुधिस्तवारे अस्मिन्निधेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्राग्नौ याप्से ओषधीषु यो रुद्रो विश्वाभुवना निवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमहितं वाचा मृत्योर्मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् यजामहे मृत्यवे स्वाहा प्राणानां गन्धर्वरुद्रोमाविशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि। अग्ना विष्णोतजोषते मावर्धन्तु वाङ्गिरः दुम्नेर्वाजेभ्रागतम् यदा देवहोर्मनुर्यज्ञनेर्बहस्पतिरक्षामदानुसकं सद्विश्वे देवा सोक्तवाचपृथिविमातर्मामाहिगुंसेर्मधुवनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतेन देवेभ्यः वातमुद्यातुं दुःशोषेण्यां मनुष्येभ्यः सम्मा देवा वन्दशोभाये पितरो न मदन्तु स्वा मदन्तो ओम शान्तिः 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 तच्छयो रावणेमहे वातयज्ञपतये दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्यगातभेद्यं षण्णास्तुद्युपदे षण्चतुष्पदे ओम शान्तिः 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 गन्धद्वारान्तराधर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामेवोपह्वये श्रियम् गन्धाभिषेको अस्तु। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ओम शान्तिः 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 हरिः ओम्।
धर्मार्थकाममोक्षचतुर्विधपुरुषार्थसिद्ध्यर्थं महामृत्युञ्जय स्वामिनः परिपूर्ण अनुग्रह प्रसाद सिद्धि द्वारा अपमृत्युदोष परिहार द्वारा मृत्युंजय स्वामी अनुग्रह प्रसाद सिद्ध्यर्थम अभिषेकाख्यं कर्म करिष्ये। ओम आदौ निर्विघ्ने व्रतमाप्त्यर्थं महागणपति ध्यानं करिष्ये। ओम गणानां गणपतिं हवामहे कविं कवीनामुपमश्रवस्तरं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनुशृण्वन्नोदनसेदसादनं श्रीमहागणाधिपतये नमः। ओम आप्यायस्य समेत विश्वतस्वामवृष्टियं भवावाजस्य संगते क्षीरेण स्नापयामि। ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवतो दैशवे नमः। नमस्ते अच्युतन्मने बाहुभ्यां कृते नमः। या देशु शिवतमाशुभं मधोवते धनः शिवाशव्यायातमतयानवर्गमतया यातेर्दुशिवातनोरघोरापापकाशिने तयानुस्तमगाषन्तमया गरिषन्ताभिताकशीः यामिषं गरिषन्तहस्ते बिभर्षस्तवे शिवाङ्गरत्रिताङ्गुरुमाहिगुंसे पुरुषं जगते शिवेन वचसा प्रागरुषाच्चानुदांसे तथा सर्वमिज्जगदेक्ष्मकं सुमनासते अध्यवोचितभिवक्ता प्रथमो दैव्योऽभिषगे अहेगस्य सर्वान् जम्भयन् सर्वाश्रयातु धान्यः असौ यस्ताम्रार्णवतबद्धस्य मङ्गलः वेते मागं रुद्राभिदोदिक्षसदा सहस्रशो वैशाखं हेडयेमहे अतव्योऽवतर्पतरेणग्रीवाभिलोहितः उतैनं गोपादसन्नदसन्नदहार्यः उतैनं विश्वाभूतान्तदष्टोमुदयातनः नमोऽस्तु मीनग्रीवाय सहस्राक्षाय मेषुजे अथो जयस्तुतत्मानहन्तेभ्यो करन्नमः प्रमञ्चधन्वनस्तमभयोरार्तयोर्जां यास्यते हस्तैषवपराधा भगवता अवतत्यधनस्त्वं सहस्राक्षशते शुधे निशीर्यशल्यानां महाशिवारस्वमनाभवा विद्यन्धनस्तवर्धिनाभिषल्यो बालभागं वदा अनेशन्नस्येषवाभरस्य संगते याते हेतुर्मे धृतमहस्ते बभूवते धनः तयात्मान् विश्वतस्तमयक्ष्मया परिभुजा नमस्ते अत्वायुधायानाथकाय भुष्णवे शुभाभ्यावचते नमो बाहुभ्यां तव धन्वने हरिते धनुना हेतुरत्नानुलक्ष्य विश्वतः अथो जयशुधिस्तवारे अस्मिन्निधेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्राग्नौ याप्सयोषधीशयो रुद्रो विश्वाभुवना निवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमहितं वाचा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानव यजामहे मृत्यवे स्वाहा प्राणानां गन्धर्वरुद्रोमाविशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि अग्ना विष्णोतजोषते मावर्धन्तु वाङ्गिरः दुम्नेर्वाजेभ्यागतं यदा देवहोर्मनुर्यज्ञरेर्बहस्पतिरक्षामदानुशकुंसद्विश्वे देव सोक्तवाचस्तुभिमातर्मामाहिगुंसेर्मधुवदिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतेन देवेभ्यः वाचमुद्यातुं दुःशोषेण्यां मनुष्येभ्यस्तम्मा देवा वन्दशोभाये पितरो न मदन्तु स्वा मदन्तो ओम शान्तिः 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 पच्छयो रावणेमहे वातयज्ञपतये दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्यगातभेद्यं षण्णास्तु द्विपदे षण्चतुष्पदे ओम शान्तिः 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 ब्रह्मद्वारान्तराधर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामेवोपत्वये श्रियम् गन्धाभिषेको अस्तु। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ओम शान्तिः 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 हरिः ओम्।
धर्मार्थकाममोक्षचतुर्विधपुरुषार्थसिद्ध्यर्थं महामृत्युञ्जय स्वामिनः परिपूर्ण अनुग्रह प्रसाद सिद्धि द्वारा अपमृत्युदोष परिहार द्वारा मृत्युंजय स्वामी अनुग्रह प्रसाद सिद्ध्यर्थम अभिषेकाख्यं कर्म करिष्ये। ओम आदौ निर्विघ्नेन समाप्त्यर्थं महागणपति ध्यानं करिष्ये। ओम गणानां गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनुशृण्वन्नोदनसेन सादनं श्रीमहागणाधिपतये नमः। ओम आप्यायस्य समेत देवश्वरस्यामवृष्टियं भवावाजस्य संगते क्षीरेण स्नापयामि। ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवतो दैषवे नमः। नमस्ते अच्युतन्मने बाहुभ्यां कृते नमः। या देषु शिवतमाशवं मधोवते धनः शिवाशव्यायातमतया नर्द्रमतया यातेर्दुशिवातनोरघोरापापकाशिने तया सर्वाषन्तमया गरिषन्ताभिताकशीः यामिषङ्गरिषन्तहस्ते बिभर्षस्तवे शिवाङ्गरत्रिताङ्गुरमाहिगं से पुरुषं जगते शिवेन वचसा त्वागर्षाच्चावदांसे तथा सर्वमिज्जगदेक्ष्मकं सुमनासते अध्यवोचितभिवक्ता प्रथमो दैव्योऽभिषगे अहेगस्य सर्वान् जम्भयन् सर्वाश्रयातु धान्यः असौ यस्ताम्रार्णवतबद्धुस्य मङ्गलः एते मागं रुद्राभिदोदिक्षतथा सहस्रशो वै सागं हेरयेमहे अतव्योऽवतर्पतरेणग्रीवाभिलोहितः उतैनं गोपातिसन्नदहार्यः उतैनं विश्वाभूतान्तदष्टामदयातनः नमोऽस्तमेनग्रीवायतः स्वाक्षाय मेषुजे अथो जयस्तुतत्मानाहन्तेभ्यो करन्नमः प्रमञ्चधन्वरस्तमभयोरार्तयोर्जाम् राष्ट्रते हस्तैषवपराधा भगवता अवतत्यधनस्तवं सहस्राक्षशते शुधे निशीर्यकल्याणां महाशिवारस्वमनाभवा विद्यन्धनस्तवर्धिनाभिषल्यो भानुभागं वदा अनेशन्नस्यैषव आभरस्य सङ्गतिः याते हेतुर्मे धृतमहस्ते बभूवते धनः तयात्मान् विश्वतस्तमयक्ष्मया परिभुजा नमस्ते अत्रायुधायानाथदाय भुष्णवे शुभाभ्यामचते नमो बाहुभ्यां तव धन्वने परिते धनुना हेतरत्नानुलक्ष्य विश्वतः अथो जयशुधिस्तवारे अस्मिन्निधेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्राग्नौ याप्से ओषधीषु यो रुद्रो विश्वाभुवना निवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमहितं वाचा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् यजामहे मृत्यवे स्वाहा प्राणानां गन्धर्वरुद्रोमाविशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि। अग्ना विष्णोदजोषते मावर्धन्तु वाङ्गिरः दुम्नेर्वाजेभ्रागतम् यदा देवहोर्मनुर्यज्ञनेर्बहस्पतिरक्षामदानुषकुंसद्विश्वे देवा सोक्तवाचपृथिविमातर्मामाहिगुंसेर्मधुवनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतेन देवेभ्यः वातमुद्यातुं विश्वसेन्यां मनुष्येभ्यः सम्मा देवा वन्दशोभाये पितरो न मदन्तु स्वा मदन्तो ओम शान्तिः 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 तच्छयो रावणेमहे वातयज्ञपतये दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्यगातभेद्यं षण्णास्तुद्युपदे षण्चतुष्पदे ओम शान्तिः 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 गन्धद्वारान्तराधर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामेवोपह्वये श्रियम् गन्धाभिषेको अस्तु। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धस्वदाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ओम शान्तिः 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 हरिः ओम्।
धर्मार्थकाममोक्षचतुर्विधपुरुषार्थसिद्ध्यर्थं महामृत्युञ्जय स्वामिनः परिपूर्ण अनुग्रह प्रसाद सिद्धि द्वारा अपमृत्युदोष परिहार द्वारा मृत्युंजय स्वामी अनुग्रह प्रसाद सिद्ध्यर्थम अभिषेकाख्यं कर्म करिष्ये। ओम आदौ निर्विघ्ने व्रतमाप्त्यर्थं महागणपति ध्यानं करिष्ये। ओम गणानां द्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तरं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनुशृण्वन्नोदनसेदसादनं श्रीमहागणाधिपतये नमः। ओम आप्यायस्य समेत विश्वतस्वामवृष्टियं भवाराजस्य संगते क्षीरेण स्नापयामि। ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवतो दैशवे नमः। नमस्ते अच्युतन्मने बाहुभ्यां कृते नमः। या देशु शिवतमाशुभं मधोवते धनः शिवाशव्यायातमतयानवर्गमदया यातेर्दुशिवातनोरघोरापापकाशिने तयानुसन्वाषन्तमया गरिषन्ताभिताकशीः यामिषङ्गरिषन्तहस्ते बिभर्षस्तवे शिवाङ्गरत्रिताङ्गुरुमाहिगं से पुरुषं जगते शिवेन वचसा प्रागरुषाच्चानुदांसे तथा सर्वमिज्जगदेक्ष्मकं सुमनासते अध्यवोचितभिवक्ता प्रथमो दैव्योऽभिषगे अहेगस्य सर्वान् जम्भयन् सर्वाश्रयातु धान्यः असौ यस्ताम्रार्णवतबभ्रुस्य मङ्गलः एते मागं रुद्राभिदोदिक्षसता सहस्रशो वैशाखं हेडयेमहे अतव्योऽवतर्पुत्रेण ग्रीवाभिलोहितः उतैनं गोपादिसन्नदहार्यः उतैनं विश्वाभूतान्तदष्टोमुदयातनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेषुजे अथो जयस्तुतत्मानहन्तेभ्यो करन्नमः प्रमञ्चधन्वनस्तमभयोरार्तयोर्जां यास्यते हस्तैषवपराधा भगवता अवतत्यधनस्तवं सहस्राक्षशते शुधे निशीर्यशल्यानां महाशिवानस्वमनाभवा विद्यन्धनस्तवर्धिनाभिषल्यो बालभागं वदा अनेशन्नस्येषवाभरस्य संगते याते हेतुर्मे धृतमहस्ते बभूवते धनः तयात्मान् विश्वतस्तमयक्ष्मया परिभुजा नमस्ते अत्वायुधायानाथकाय भुष्णवे शुभाभ्यामचते नमो बाहुभ्यां तव धन्वने हरिते धनुना हेतरत्नानुलक्ष्य विश्वतः अथो जयशुधिस्तवारे अस्मिन्निधेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्राग्नौ याप्सयोषधीशयो रुद्रो विश्वाभुवना निवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमहितं वाचा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानव यजामहे मृत्यवे स्वाहा प्राणानां गन्धर्वरुद्रोमाविशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि अग्ना विष्णोतजोषते मावर्धन्तु वाङ्गिरः दुम्नेर्वाजेभ्रागतं यदा देवोर्मनुर्यज्ञनेर्बहस्पतिरक्षामदानुशकं सुषद्विश्वे देव सोक्तवादपृथिविमातर्मामाहिगंसेर्मधुवदिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतेन देवेभ्यः वातमुद्यातुकं दक्षोषेण्यां मनुष्येभ्यः सम्मा देवा वन्दशोभाये पितरो न मदन्तु स्वा मदन्तो ओम शान्तिः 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 तच्छ्रयो रावणेमहे वातयज्ञपतये दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्यगातभेद्यं षण्णास्तु द्विपदे षण्चतुष्पदे ओम शान्तिः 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 ब्रह्मद्वारान्तराधर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामेवोपह्वये श्रियम् गन्धाभिषेको अस्तु। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ओम शान्तिः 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 हरिः ओम्।
धर्मार्थकाममोक्षचतुर्विधपुरुषार्थसिद्ध्यर्थं महामृत्युञ्जय स्वामिनः परिपूर्ण अनुग्रह प्रसाद सिद्धि द्वारा अपमृत्युदोष परिहार द्वारा मृत्युंजय स्वामी अनुग्रह प्रसाद सिद्ध्यर्थम अभिषेकाख्यं कर्म करिष्ये। ओम आदौ निर्विघ्नेन समाप्त्यर्थं महागणपति ध्यानं करिष्ये। ओम गणानां गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आरुष्यन्वन्नोदनसेवसादनं श्रीमहागणाधिपतये नमः। ओम आप्यायस्य समेत विश्वतस्यावृष्टियं भवावाजस्य संगते क्षीरेण स्नापयामि। ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवतो दैशवे नमः। नमस्ते अच्युतन्मने बाहुभ्यां ददे नमः। या देशु शिवतमाशवं मधोवते धनः शिवाशव्यायातमतयानर्द्रमतया यातेर्दुशिवातनोरघोरापापकाशिने तयानुसन्निवासन्तमया गरिषन्ताभिताकशीः यामिषङ्गरिषन्तहस्ते बिभर्षस्तवे शिवाङ्गरत्रिताङ्गुरमाहिगुंसे पुरुषं जगते शिवेन वचसा त्वागरुषाच्चावदांसे तथा सर्वमिज्जगदेष्मकं सुमनासते अध्यवोचितभिवक्ता प्रथमो दैव्योऽभिषगे अहेगस्य सर्वान् जम्भयन् सर्वाश्रयातु धान्यः असौ यस्ताम्रार्णवतबभ्रुस्य मङ्गलः एते मागं रुद्राभिदोदिक्षतथा सहस्रशो वै सागं हेरयेमहे अतव्योऽतर्पतनीलग्रीवोऽविलोहितः उतैनं गोपादसन्नदहार्यः उतैनं विश्वाभूतान्तदष्टोमुदयातनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेषुजे अथो जयस्तुतत्मानहन्तेभ्यो करन्नमः प्रमञ्चधन्वरस्तमभयोरार्तयोर्जाम् राष्ट्रते हस्तैषवपराधा भगवता अवतत्यधनस्तवं सहस्राक्षशते शुधे निशीर्यकल्याणां महाशिवानश्वमनाभवा विद्यन्धनस्तवर्धिनाभिषल्यो भानुभागं वदा अनेशन्नस्यैषव आभरस्य संगते याते हेतुर्मे धृतमहस्ते बभूवते धनः तयात्मान् विश्वतस्तमयक्ष्मया परिभुजा नमस्ते अत्रायुधायानाथकाय भुष्णवे शुभाभ्यामचते नमो बाहुभ्यां तव धन्वने परिते धनुना हेतरत्नानुलक्ष्य विश्वतः अथो जयशुधिस्तवारे अस्मिन्निधेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्राग्नौ याप्से ओषधीषु रुद्रो विश्वाभुवना निवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमहितं वाचा मृत्योमर्त्याय हन्तवे तान् लिग्नस्य मायया सर्वान् यजामहे मृत्यवे स्वाहा प्राणानां गन्धर्वरुद्रोमाविशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि। अग्ना विष्णोतजोषते मावर्धन्तु वाङ्गिरः दुम्नेर्वाजेभ्रागतम् यदा देवहोर्मनुर्यज्ञनेर्बहस्पतिरक्षामदानुसकुंसद्विश्वे देवा सोक्तवाचपृथिविमातर्मामाहिगुंसेर्मधुवनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतेन देवेभ्यः वातमुद्यातुं दुःशोषेण्यां मनुष्येभ्यः सम्मा देवा वन्दशोभाये पितरो न मदन्तु स्वा मदन्तो ओम शान्तिः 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 तच्छयो रावणेमहे वातयज्ञपतये दैवे स्वस्ति पुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्यगातभेद्यं षण्णास्तुद्युपदे षण्चतुष्पदे ओम शान्तिः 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 गन्धद्वारान्तराधर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामेवोपह्वये श्रियम् गन्धाभिषेको अस्तु। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धस्वदाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ओम शान्तिः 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 हरिः ओम्।
धर्मार्थकाममोक्षचतुर्विधपुरुषार्थसिद्ध्यर्थं महामृत्युञ्जय स्वामिनः परिपूर्ण अनुग्रह प्रसाद सिद्धि द्वारा अपमृत्युदोष परिहार द्वारा मृत्युंजय स्वामी अनुग्रह प्रसाद सिद्ध्यर्थम अभिषेकाख्यं कर्म करिष्ये। ओम आदौ निर्विघ्ने व्रतमाप्त्यर्थं महागणपति ध्यानं करिष्ये। ओम गणानां गणपतिं हवामहे कविं कवीनामुपमश्रवस्तरं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनुशृण्वन्नोदनसेदसादनं श्रीमहागणाधिपतये नमः। ओम आप्यायस्य समेत विश्वतस्वामवृष्टियं भवाराजस्य संगते क्षीरेण स्नापयामि। ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवतो दैशवे नमः। नमस्ते अच्युतन्मने बाहुभ्यां कृते नमः। या देशु शिवतमाशुभं मधोवते धनः शिवाशव्यायातमतयानवर्गमतया यातेर्दुशिवातनोरघोरापापकाशिने तयानुसन्वाषन्तमया गरिषन्ताभिताकशीः यामिषङ्गरिषन्तहस्ते बिभर्षस्तवे शिवाङ्गरत्रिताङ्गुरुमाहिगुंसे पुरुषं जगते शिवेन वचसा त्वागर्षाच्चावदांसे तथा सर्वमिज्जगदेक्ष्मकं सुमनासते अध्यवोचितभिवक्ता प्रथमो दैव्योऽभिषगे अहेगस्य सर्वान् जम्भयन् सर्वाश्रयातु धान्यः असौ यस्ताम्रार्णवतबद्धस्य मङ्गलः एते मागं रुद्राभिदोदिक्षसता सहस्रशो वैशाखं हेडयेमहे अतव्योऽवतर्पुत्रेण ग्रीवाभिलोहितः उतेन गोपादसन्नदहार्यः उतेन विश्वाभूतान्तदष्टामृतयातनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेषुषे अथो जयस्तुतत्मानहन्तेभ्यो करन्नमः प्रपञ्चधन्वनस्तमभयोरार्तयोर्जां यास्यते हस्तैषवपराधा भगवता अवतत्यधनस्तवं सहस्राक्षशते शुधे नैशेर्यकल्याणां महाशिवारस्वमनाभवा विद्यन्धनस्तवर्धिनाभिषल्यो बालभागं वदा अनेसन्नस्येषवाभरस्य संगते याते हेतुर्मे धृतमहस्ते बभूवते धनः तयात्मान् विश्वतस्तमयक्ष्मया परिभुजा नमस्ते अत्वायुधायानाथकाय भुष्णवे शुभाभ्यामचते नमो बाहुभ्यां तव धन्वने हरिते धनुना हेतुरत्नानुलक्ष्य विश्वतः अथो जयशुधिस्तवारे अस्मिन्निधेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्राग्नौ याप्सयोषधीशयो रुद्रो विश्वाभुवना निवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमहितं वाचा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् यजामहे मृत्यवे स्वाहा प्राणानां गन्धर्वरुद्रोमाविशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि। अग्ना विष्णोतजोषते मावर्धन्तु वाङ्गिरः दुम्नेर्वाजेभ्यागतं यदा देवहोर्मनुर्यज्ञरेर्बहस्पतिरक्षामदानुशकुंसद्विश्वे देव सोक्तवाचपृथिविमातर्मामाहिगुंसेर्मधुवदिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतेन देवेभ्यः वाचमुद्यातुं विश्वसेन्यां मनुष्येभ्यः सम्मा देवा वन्दशोभाये पितरो न मदन्तु स्वा मदन्तो ओम शान्तिः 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 तच्छयो रावणेमहे वातयज्ञाय वातयज्ञपतये दैवे स्वस्तिरत्नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्यगातभेद्यं षण्णास्तु द्विपदे षण्चतुष्पदे ओम शान्तिः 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 ब्रह्मद्वारान्तराधर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामेवोपत्वये श्रियम् गन्धाभिषेको अस्तु। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ओम शान्तिः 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 हरिः ओम।
धर्मार्थकाममोक्षचतुर्विधपुरुषार्थसिद्ध्यर्थं महामृत्युञ्जय स्वामिनः परिपूर्ण अनुग्रह प्रसाद सिद्धि द्वारा अपमृत्युदोष परिहार द्वारा मृत्युंजय स्वामी अनुग्रह प्रसाद सिद्ध्यर्थम अभिषेकाख्यं कर्म करिष्ये। ओम आदौ निर्विघ्नेन समाप्त्यर्थं महागणपति ध्यानं करिष्ये। ओम गणानां गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आरुष्यन्वन्नोदनसेनसादनं श्रीमहागणाधिपतये नमः। ओम आप्यायस्य समेत देवश्वरस्य वृष्टियं भवाराजस्य संगते क्षीरेण स्नापयामि। ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवतो दैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यां ददे नमः। या देषु शिवतमाशवं मधोवते धनः शिवाशव्यायातमतयानर्द्रमतया यातेर्दुशिवातनोरघोरापापकाशिने तयानुसन्निवासन्तमया गरिषन्ताभितागशीः यामिषङ्गरिषन्तहस्ते बिभर्षस्तवे शिवाङ्गरत्रिताङ्गुरमाहिगुंसे पुरुषं जगते शिवेन वचसा त्वागरुषाच्चावदांसे तथा सर्वमिज्जगदेष्मकं सुमनासते अध्यवोचितभिवक्ता प्रथमो दैव्योऽभिषगे अहेगस्य सर्वान् जम्भयन् सर्वाश्रयातु धान्यः असौ यस्ताम्रार्णवतबद्धुस्य मङ्गलः एते मागं रुद्राभिदोदिक्षतथा सहस्रशो वै सागं हेरयेमहे अतव्योतर्पत्रेणग्रीवाभिलोहितः उतैनं गोपादसन्नदहार्यः उतैनं विश्वाभूतान्तदष्टामदयातनः नमोऽस्तु मीनग्रीवायतः स्वाक्षाय मेषुजे अथो जयस्तुतत्मानहन्तेभ्यो करन्नमः प्रमञ्चधन्वरस्तमभयोरार्तयोर्जाम् राष्ट्रते हस्तैषमपराधा भगवता अवतत्यधनस्तवं सहस्राक्षशते शुधे निशीर्यकल्याणां महाशिवानश्वमनाभवा विद्यन्धनस्तवर्धिनाभिषल्यो बालभागं वदा अनेशन्नस्यैषमाभरस्य संगते याते हेतुर्मे धृतमहस्ते बभूवते धनः तयात्मान् विश्वतस्तमयक्ष्मया परिभुजा नमस्ते अत्रायुधायानाथकाय भुष्णवे शुभाभ्यागतते नमो बाहुभ्यां तव धन्वने परिते धनुना हेतरत्नानुलक्ष्य विश्वतः अथो जयशुधिस्तवारे अस्मिन्निधेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्राग्नौ याप्से ओषधीषु रुद्रो विश्वाभुवना निवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमहितं वाचा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् यजामहे मृत्यवे स्वाहा प्राणानां गन्धर्वरुद्रोमाविशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि। अग्ना विष्णोदजोषते मावर्धन्तु वाङ्गिरः दुम्नेर्वाजेभ्रागतम् यदा देवहोर्मनुर्यज्ञनेर्बहस्पतिरक्षामदानुषकुंसद्विश्वे देवा सोक्तवातपृथिविमातर्मामाहिगुंसेर्मधुवनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतेन देवेभ्यः वातमुद्यातुं विश्वसेन्यां मनुष्येभ्यः सम्मा देवा वन्दशोभाये पितरो न मदन्तु स्वा मदन्तो ओम शान्तिः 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 तच्छ्यो रावणेमहे वातयज्ञपतये दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ओर्ध्वन्यगातभेद्यं षण्णास्तुद्युपदे षण्चतुष्पदे ओम शान्तिः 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 गन्धद्वारान्तराधर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामेवोपह्वये श्रियम् गन्धाभिषेको अस्तु। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धस्वदाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ओम शान्तिः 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 हरिः ओम्।
धर्मार्थकाममोक्षचतुर्विधपुरुषार्थसिद्ध्यर्थं महामृत्युञ्जय स्वामिनः परिपूर्ण अनुग्रह प्रसाद सिद्धि द्वारा अपमृत्युदोष परिहार द्वारा मृत्युंजय स्वामी अनुग्रह प्रसाद सिद्ध्यर्थम अभिषेकाख्यं कर्म करिष्ये। ओम आदौ निर्विघ्ने व्रतमाप्त्यर्थं महागणपति ध्यानं करिष्ये। ओम गणानां द्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तरं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनुशृण्वन्नोदनसेन सादनं श्रीमहागणाधिपतये नमः। ओम आप्यायस्य समेत विश्वतस्वामवृष्टियं भवाराजस्य संगते क्षीरेण स्नापयामि। ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवतो दैशवे नमः। नमस्ते अच्युतन्मने बाहुभ्यां कृते नमः। या देशु शिवतमाशुभं मधोवते धनः शिवाशव्यायातमतयानवर्गमतया यातेर्दुशिवातनोरघोरापापकाशिने तयानुसन्वाषन्तमया गरिषन्ताभिताकशीयुः यामिषङ्गरिषन्तहस्ते बिभर्षस्तवे शिवाङ्गरत्रिताङ्गुरुमाहिगुंसे पुरुषं जगते शिवेन वचसा प्रागरुषाच्चानुदांसे तथा सर्वमिज्जगदेक्ष्मकं सुमनासते अध्यवोचितभिवक्ता प्रथमो दैव्योऽभिषगे अहेगस्य सर्वान् जम्भयन् सर्वाश्रयातु धान्यः असौ यस्ताम्रार्णवतमभ्युस्य मङ्गलः वेचे मागं रुद्राभिदोदिक्षसता सहस्रशो वैशाखं हेडयेमहे अतव्योऽवतर्पुत्रेण ग्रीवाभिलोहितः उतैनं गोपादसन्नदहार्यः उतैनं विश्वाभूतान्तदष्टामृतयातनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेषुषे अथो जयस्तुतत्मानहन्तेभ्यो करन् नमः। प्रमञ्चधन्वनस्तमभयोरार्तयोर्जां यास्यते हस्तैषवपराधा भगवता अवतत्यधनस्त्वं सहस्राक्षशते शुधे निशीर्यशल्यानां महाशिवानस्वमनाभवा विद्यन्धनस्तवर्धिनाभिषल्यो बालभागं वदा अनेसन्नस्येषवाभरस्य संगते याते हेतुर्मे नृत्तमहस्ते बभूवते धनः तयात्मान् विश्वतस्तमयक्ष्मया परिभुजा नमस्ते अत्वायुधायानाथकाय भुष्णवे शुभाभ्यामचते नमो बाहुभ्यां तव धन्वने हरिते धनुना हेतुरत्नानुलक्ष्य विश्वतः अथो जयशुधिस्तवारे अस्मिन्निधे हितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्राग्नौ याप्से ओषधीषु रुद्रो विश्वाभुवना निवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमहितं वाचा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानव यजामहे मृत्यवे स्वाहा प्राणानां गन्धर्वरुद्रोमाविशान्तकः तेनान्नेनाप्याय स्वा नमो रुद्राय विष्णवे मृत्युर्मे पाहि। अग्ना विष्णोतजोषते मावर्धन्तु वाङ्गिरः दुम्नेर्वाजेभ्यागतं यदा देवहोर्मनुर्यज्ञरेर्बहस्पतिरक्षामदानुशकुंसद्विश्वे देव सोक्तवाचपृथिविमातर्मामाहिगुंसेर्मधुवनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतेन देवेभ्यः वाचमुद्यातुं विश्वसेन्यां मनुष्येभ्यः सम्मा देवा वन्दशोभाये पितरो न मदन्तु स्वा मदन्तो ओम शान्तिः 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 तच्छ्यो रावणेमहे वातयज्ञाय वातयज्ञपतये दैवे स्वस्तिरत्नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्यगातभेद्यं षण्णास्तु द्विपदे षण्चतुष्पदे ओम शान्तिः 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 ब्रह्मद्वारान्तराधर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामेवोपत्वये श्रियम् गन्धाभिषेको अस्तु। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ओम शान्तिः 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 हरिः ओम्।
धर्मार्थकाममोक्षचतुर्विधपुरुषार्थसिद्ध्यर्थं महामृत्युञ्जय स्वामिनः परिपूर्ण अनुग्रह प्रसाद सिद्धि द्वारा अपमृत्युदोष परिहार द्वारा मृत्युंजय स्वामी अनुग्रह प्रसाद सिद्ध्यर्थम अभिषेकाख्यं कर्म करिष्ये। ओम आदौ निर्विघ्नेन समाप्त्यर्थं महागणपति ध्यानं करिष्ये। ओम गणानां द्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आरुष्यन्वन्नोदनस्य साधनं श्री महागणाधिपतये नमः। ओम आप्यायस्य समेत देविश्वरस्यामवृष्टियं भवावाजस्य संगते क्षीरेण स्नापयामि। ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवतो दैषवे नमः। नमस्ते अच्युतन्मने बाहुभ्यां ददे नमः। या देषु शिवतमाशवं मधोवते धनः शिवाशव्यायातमतयानर्ग्रमतया यातेर्दुशिवातनोरघोरापापकाशिने तयानुसन्निवासन्तमया गरिषन्ताभिताकशीः यामिषङ्गरिषन्तहस्ते बिभर्षस्तवे शिवाङ्गरत्रिताङ्गुरमाहिगुंसे पुरुषं जगते शिवेन वचसा त्वागरुषाच्चावदांसे तथा सर्वमिज्जगदेक्ष्मकं सुमनासते अध्यवोचितभिवक्ता प्रथमो दैव्योऽभिषगे अहेगस्य सर्वान् जम्भयन् सर्वाश्रयातु धान्यः असौ यस्ताम्रार्णवतबभ्रुस्य मङ्गलः एते मागं रुद्राभिदोदिक्षसदा सहस्रशो वै सागं हेरयेमहे अतव्योऽवितर्पतरेणग्रीवोऽविलोहितः उतैनं गोपादसन्नदहार्यः उतैनं विश्वाभूतान्तदष्टोमुदयातनः नमोऽस्तु मीनग्रीवायतः स्वाक्षाय मेषुजे अथो जयस्तुदत्मानाहन्तेभ्यो करन्नमः प्रमञ्चधन्वरस्तमभयोरार्तयोर्जाम् राष्ट्रते हस्तैषवपराधा भगवता अवतत्यधनस्तवं सहस्राक्षशते शुधे निशीर्यकल्याणां महाशिवानश्वमनाभवा विद्यन्धनस्ववर्धिनाभिषल्यो बालभागं वदा अनेशन्नस्यैषव आभरस्य संगते याते हेतुर्मे हस्तमहस्ते बभूवदेशनः तयात्मान् विश्वतस्तमयक्ष्मया परिभुजा नमस्ते अत्रायुधायानाथकाय भुष्णवे शुभाभ्यागतते नमो बाहुभ्यां तव धन्वने परिते धनुना हेतरत्नानुलक्ष्य विश्वतः अथो जयशुधिस्तवारे अस्मिन्निधेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्राग्नौ याप्से ओषधीषु रुद्रो विश्वाभुवना निवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमहितं वाचा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानव यजामहे मृत्यवे स्वाहा प्राणानां गन्धर्वरुद्रोमाविशान्तकः तेनान्नेनाप्याय स्वा नमो रुद्राय विष्णवे मृत्युर्मे पाहि अग्ना विष्णुतजोषते मावर्धन्तु वाङ्गिरः दुम्नेर्वाजेभ्रागतम् इदा देवहोर्मनुर्यज्ञरेर्बहस्पतिरक्षामदानुषकुंसद्विश्वे देवा सोक्तवातपृथिविमातर्मामाहिगुंसेर्मधुवनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतेन देवेभ्यः वातमुद्यातुं विश्वसेन्यां मनुष्येभ्यः सम्मा देवा वन्दशोभाये पितरो न मदन्तु स्वा मदन्तो ओम शान्तिः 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 तच्छयो रावणेमहे वातयज्ञपतये दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ओर्ध्वन्यगातभेद्यं षण्णास्तुद्युपदे षण्चतुष्पदे ओम शान्तिः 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 गन्धद्वारान्तराधर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामेवोपह्वये श्रियम् गन्धाभिषेको अस्तु। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धस्वदाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ओम शान्तिः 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 हरिः ओम्।
धर्मार्थकाममोक्षचतुर्विधपुरुषार्थसिद्ध्यर्थं महामृत्युञ्जय स्वामिनः परिपूर्ण अनुग्रह प्रसाद सिद्धि द्वारा अपमृत्युदोष परिहार द्वारा मृत्युंजय स्वामी अनुग्रह प्रसाद सिद्ध्यर्थम अभिषेकाख्यं कर्म करिष्ये। ओम आदौ निर्विघ्ने व्रतमाप्त्यर्थं महागणपति ध्यानं करिष्ये। ओम गणानां द्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनुशृण्वन्नोदनसेदसादनं श्रीमहागणाधिपतये नमः। ओम आप्यायस्य समेत विश्वतस्वामवृष्टियं भवाराजस्य संगते क्षीरेण स्नापयामि। ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवतो दैशवे नमः। नमस्ते अच्युतन्मने बाहुभ्यां कृते नमः। या देशु शिवतमाशुभं मधोवते धनः शिवाशव्यायातमतयानवर्गमतया यातेर्दुशिवातनोरघोरापापकाशिने तयानुसन्वाषन्तमया गरिषन्ताभिताकशीः यामिषं गरिषन्तहस्ते बिभर्षस्तवे शिवाङ्गरत्रिताङ्गुरमाहिगंसे पुरुषं जगते शिवेन वचसा प्रागर्षाच्चावदांसे तथा सर्वमिज्जगदेक्ष्मकं सुमनासते अध्यवोचितभिवक्ता प्रथमो दैव्योऽभिषगे अहेगस्य सर्वान् जम्भयन् सर्वाश्रयातु धान्यः असौ यस्ताम्रार्णवतबभ्रुस्य मङ्गलः एते मागं रुद्राभिदोदिक्षसता सहस्रशो वैशाखं हेडयेमहे अतव्योऽवतर्पुत्रेण ग्रीवाभिलोहितः उतेन गोपादसन्नदहार्यः उतेन विश्वाभूतान्तदष्टामृतयातनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेषुषे अथो जयस्तुतत्मानहन्तेभ्यो करन्नमः प्रमञ्चधन्वरस्तमभयोरार्तयोर्जां यास्यते हस्तैषवपराधा भगवता अवतत्यधनस्तवं सहस्राक्षशते शुधे निशीर्यशल्यानां महाशिवारस्वमनाभवा विद्यन्धनस्तवर्धिनाभिषल्यो बालभागं वदा अनेसन्नस्येषवाभरस्य संगते याते हेतुर्मे धृतमहस्ते बभूवते धनः तयात्मान् विश्वतस्तमयक्ष्मया परिभुजा नमस्ते अत्वायुधायानाथकाय भुष्णवे शुभाभ्यावचते नमो बाहुभ्यां तव धन्वने हरिते धनुना हेतरत्नानुनक्ष विश्वतः अथो जयशुधिस्तवारे अस्मिन्निधे हितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्राग्नौ याप्से ओषधीषु रुद्रो विश्वाभुवना निवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमहितं वाचा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानव यजामहे मृत्यवे स्वाहा प्राणानां गन्धर्वरुद्रोमाविशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि अग्ना विष्णोतजोषते मावर्धन्तु वाङ्गिरः दुम्नेर्वाजेभ्यागतं यदा देवहोर्मनुर्यज्ञनेर्बहस्पतिरक्षामदानुशकुंसद्विश्वे देव सोक्तवाचपृथिविमातर्मामाहिगुंसेर्मधुवनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतेन देवेभ्यः वाचमुद्यातुं विश्वसेन्यां मनुष्येभ्यस्तम्मा देवा वन्दशोभाये पितरो न मदन्तु स्वा मदन्तो ओम शान्तिः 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 तच्छ्रयो रावणेमहे वातयज्ञपतये दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्यगातभेद्यं षण्णास्तु द्विपदे षण्चतुष्पदे ओम शान्तिः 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 ब्रह्मद्वारान्तराधर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामेवोपह्वये श्रियम् गन्धाभिषेको अस्तु। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ओम शान्तिः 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 हरिः ओम्।
धर्मार्थकाममोक्षचतुर्विधपुरुषार्थसिद्ध्यर्थं महामृत्युञ्जय स्वामिनः परिपूर्ण अनुग्रह प्रसाद सिद्धि द्वारा अपमृत्युदोष परिहार द्वारा मृत्युंजय स्वामी अनुग्रह प्रसाद सिद्ध्यर्थम अभिषेकाख्यं कर्म करिष्ये। ओम आदौ निर्विघ्नव्रतमाप्त्यर्थं महागणपति ध्यानं करिष्ये। ओम गणानां गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आरुष्यन्वन्नोदनसेवसादनं श्रीमहागणाधिपतये नमः। ओम आप्यायस्य समेत विश्वतस्वामवृष्टियं भवाराजस्य संगते क्षीरेण स्नापयामि। ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवतो दैषवे नमः। नमस्ते अच्युतन्मने बाहुभ्यां ददे नमः। या देषु शिवतमाशवं मधोवते धनः शिवाशव्यायातमतयानर्द्रमतया यातेर्दुशिवातनोरघोरापापकाशिने तयानुसन्वासन्तमया गरिषन्ताभिताकशीः यामिषङ्गरिषन्तहस्ते बिभर्षस्तवे शिवाङ्गरत्रिताङ्गुरमाहिगुंसे पुरुषं जगते शिवेन वचसा त्वागरुषाच्चावदांसे तथा सर्वमिज्जगदेष्मकं सुमनासते अध्यवोचितभिवक्ता प्रथमो दैव्योऽभिषगे अहेगस्य सर्वान् जम्भयन् सर्वाश्रयातु धान्यः असौ यस्ताम्रार्णवतबभ्रुस्य मङ्गलः एते मागं रुद्राभिदोदिक्षसदा सहस्रशो वै सागं हेरयेमहे अतव्योतर्पत्रेणग्रीवाभिलोहितः उतैनं गोपादसन्नदहार्यः उतैनं विश्वाभूतान्तदष्टोमुदयातनः नमोऽस्तु मीनग्रीवायतः प्राक्षाय मेषुजे अथो जयस्तुदत्मानाहन्तेभ्यो करन्नमः प्रमञ्चधन्वरस्तमुभयोरार्तयोर्जाम् राष्ट्रते हस्तैषवपराधा भगवता अवतत्यधनस्तवं सहस्राक्षशतेषुधे निशीर्यकल्याणां महाशिवानस्वमनाभवा विद्यन्धनस्ववर्धिनाभिषल्यो बालभागं मुदा अनेशन्नस्यैषव आभरस्य सङ्गतेः याते हेतुर्मे हस्तमहस्ते बभूवदेशनः तयात्मान् विश्वतस्तमयक्ष्मया परिभुजा नमस्ते अत्रायुधायानाथकाय भुष्णवे शुभाभ्यामचते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतरत्नानुलक्ष्य विश्वतः अथो जयशुधिस्तवारे अस्मिन्निधेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्राग्नौ याप्से ओषधीषु रुद्रो विश्वाभुवना निवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमहितं वाचा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानव यजामहे मृत्यवे स्वाहा प्राणानां गन्धर्वरुद्रोमाविशान्तकः तेनान्नेनाप्याय स्वा नमो रुद्राय विष्णवे मृत्युर्मे पाहि अग्ना विष्णुतजोषते मावर्धन्तु वाङ्गिरः दुम्नेर्वाजेभ्रागतम् यदा देवहोर्मनुर्यज्ञनेर्बहस्पतिरक्षामदानुशकुंसद्विश्वे देवा सोक्तवादपृथिवीमातर्मामाहिगुंसेर्मधुवनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतेन देवेभ्यः वातमुद्यातुं विश्वसेन्यां मनुष्येभ्यः सम्मा देवा वन्दशोभाये पितरो न मदन्तु स्वा मदन्तो ओम शान्तिः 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 तच्छ्यो रावणेमहे वातयज्ञपतये दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ओर्ध्वन्यगातभेद्यं षण्णास्तुद्युपदे षण्चतुष्पदे ओम शान्तिः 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 गन्धद्वारान्तराधर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामेवोपत्वये श्रियम् गन्धाभिषेको अस्तु। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धस्वदाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ओम शान्तिः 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 हरिः ओम्।
धर्मार्थकाममोक्षचतुर्विधपुरुषार्थसिद्ध्यर्थं महामृत्युञ्जय स्वामिनः परिपूर्ण अनुग्रह प्रसाद सिद्धि द्वारा अपमृत्युदोष परिहार द्वारा मृत्युंजय स्वामी अनुग्रह प्रसाद सिद्ध्यर्थम अभिषेकाख्यं कर्म करिष्ये। ओम आदौ निर्विघ्ने व्रतमाप्त्यर्थं महागणपति ध्यानं करिष्ये। ओम गणानां द्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनुशृण्वन्नोदनसेदसादनं श्रीमहागणाधिपतये नमः। ओम आप्यायस्य समेत विश्वतस्वामवृष्टियं भवावाजस्य संगते क्षीरेण स्नापयामि। ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवतो दैशवे नमः। नमस्ते अच्युतन्मने बाहुभ्यां कृते नमः। या देशु शिवतमाशुभं मधोवते धनः शिवाशव्यायातमतयानवर्गमतया यातेर्दुशिवातनोरघोरापापकाशिने तयानुसन्वाषन्तमया गरिषन्ताभिताकशीयुः यामिषङ्गरिषन्तहस्ते बिभर्षस्तवे शिवाङ्गरत्रिताङ्गुरमाहिगंसे पुरुषं जगते शिवेन वचसा प्रागरुषाच्चावदांसे तथा सर्वमिज्जगदेक्ष्मकं सुमनासते अध्यवोचितभिवक्ता प्रथमो दैव्योऽभिषगे अहेगस्य सर्वान् जम्भयन् सर्वाश्रयातु धान्यः असौ यस्ताम्रार्णवतबद्धुस्य मङ्गलः एते मागं रुद्राभिदोदिक्षसता सहस्रशो वैशाखं हेदयेमहे अतव्योऽवतर्पुत्रेण ग्रीवाभिलोहितः उतैनं गोपादसन्नदहार्यः उतैनं विश्वाभूतान्तदष्टामृतयातनः नमोऽस्तु मीनग्रीवाय सहस्राक्षाय मेषुजे अथो जयस्तुतत्मानहन्तेभ्यो करन्नमः प्रपञ्चधन्वरस्वमुभयोरार्तयोर्जां यास्यते हस्तैषवपराधा भगवता अवतत्यधनस्त्वं सहस्राक्षशते शुधे निशीर्यशल्यानां मुखाशुभोरस्वमनाभवा विद्यन्धनस्ववर्धिनाभिषल्यो भानुभागं वदा अनेसन्नस्येषवाभरस्य संगते याते हेतुर्मे धृतमहस्ते बभूवते धनः तयात्मान् विश्वतस्तमयक्ष्मया परिभुजा नमस्ते अत्वायुधायानाथकाय भुष्णवे शुभाभ्यामचते नमो बाहुभ्यां तव धन्वने हरिते धनुना हेतुरत्नानुलक्ष्य विश्वतः अथो जयशुधिस्तवारे अस्मिन्निधे हितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्राग्नौ याप्से ओषधीषु यो रुद्रो विश्वाभुवना निवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमहितं वाचा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानव यजामहे मृत्यवे स्वाहा प्राणानां गन्धर्वरुद्रोमाविशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि अग्ना विष्णोतजोषते मावर्धन्तु वाङ्गिरः दुम्नेर्वाजेभ्यागतं यदा देवोर्मनुर्यज्ञनेर्बहस्पतिरक्षामदानुशकं सुषद्विश्वे देव सोक्तवाचपृथिविमातर्मामाहिगंसेर्मधुवनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतेन देवेभ्यः वाचमुद्यातुं दुःशोषेण्यां मनुष्येभ्यस्तम्मा देवा वन्दशोभाये पितरो न मदन्तु स्वा मदन्तो ओम शान्तिः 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 तच्छयो रावणेमहे वातयज्ञपतये दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्यगातभेद्यं शन्नास्तु द्विपदे शञ्चतुष्पदे ओम शान्तिः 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 गन्धद्वारान्तराधर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामेवोपत्वये श्रियम् गन्धाभिषेको अस्तु। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ओम शान्तिः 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 हरिः ओम्।
धर्मार्थकाममोक्षचतुर्विधपुरुषार्थसिद्ध्यर्थं महामृत्युञ्जय स्वामिनः परिपूर्ण अनुग्रह प्रसाद सिद्धि द्वारा अपमृत्युदोष परिहार द्वारा मृत्युंजय स्वामी अनुग्रह प्रसाद सिद्ध्यर्थम अभिषेकाख्यं कर्म करिष्ये। ओम आदौ निर्विघ्नेन समाप्त्यर्थं महागणपति ध्यानं करिष्ये। ओम गणानां द्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनुशृण्वन्नोदनस्य सादनं श्री महागणाधिपतये नमः। ओम आप्यायस्य समेत देविश्वरस्यामवृष्टियं भवाराजस्य संगते क्षीरेण स्नापयामि। ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवतो दैषवे नमः। नमस्ते अच्युतन्मने बाहुभ्यां तते नमः। या देषु शिवतमाशवं मधोवते धनः शिवाशव्यायातमतयानर्द्रमतया यातेर्दुशिवातनोरघोरापापकाशिने तयानुसन्वासन्तमया गरिषन्ताभिताकशीः यामिषङ्गरिषन्तहस्ते बिभर्षस्तवे शिवाङ्गरत्रिताङ्गुरमाहिगुंसे पुरुषं जगते शिवेन वचसा प्रागरुषाच्चावदांसे तथा सर्वमिज्जगदेष्मकं सुमनासते अध्यवोचितभिवक्ता प्रथमो दैव्योऽभिषगे अहेगस्य सर्वान् जम्भयन् सर्वाश्रयातु धान्यः असौ यस्ताम्रार्णवतबभ्रुस्य मङ्गलः एते मागं रुद्राभिदोदिक्षसता सहस्रशो वै सागं हेरयेमहे अतव्योऽतर्पतरेणग्रीवाभिलोहितः उतैनं गोपादसन्नदहार्यः उतैनं विश्वाभूतान्तदष्टोमुदयातनः नमोऽस्तु मेनग्रीवायतः प्राक्षाय मेषुजे अथो जयस्तुतत्मानाहन्तेभ्यो करन्नमः प्रमञ्चधन्वरस्तमभयोरार्तयोर्जाम् राष्ट्रते हस्तैषवपराधा भगवता अवतत्यधनस्तवं सहस्राक्षशतेषुधे निशीर्यकल्याणां महाशिवानश्रमणाभवा विद्यन्धनस्तवर्धिनाभिषल्यो भानुभागं वदा अनेशन्नस्यैषव आभरस्य सङ्गतेः याते हेतुर्मे नृत्तमहस्ते बभूवदेशनः तयात्मान् विश्वतस्तमयक्ष्मया परिभुजा नमस्ते अप्रायुधायानाथदाय भुष्णवे शुभाभ्यागतते नमो बाहुभ्यां तव धन्वने परिते धनुना हेतरत्नानुलक्ष्य विश्वतः अथो जयसुधिस्तवारे अस्मिन्निधेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्राग्नौ याप्से ओषधीषु यो रुद्रो विश्वाभुवना निवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमहितं वाचा मृत्योर्मर्त्याय हन्तवे तान् यज्ञस्य मायजातर्वानव यजामहे मृत्यवे स्वाहा प्राणानां गन्धर्वरुद्रोमाविशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि। अग्ना विष्णोदजोषते मावर्धन्तु वाङ्गिरः दुम्नेर्वाजेभ्रागतम् इदा देवहोर्मनुर्यज्ञनेर्बहस्पतिरक्षामदानुशकुंसद्विश्वे देवा सोक्तवादपृथिविमातर्मामाहिंसेर्मधुवनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतेन् देवेभ्यः वातमुद्यातुं दुःशोषेण्यां मनुष्येभ्यः सम्मा देवा वन्दशोभाये पितरो न मदन्तु स्वा मदन्तो ओम शान्तिः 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 पच्छयो रावणेमहे वातयज्ञपतये दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ओर्ध्वन्यगातभेद्यं षण्णास्तु द्विपदे षण्चतुष्पदे ओम शान्तिः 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 गन्धद्वारान्तराधर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामेवोपत्वये श्रियम् गन्धाभिषेको अस्तु। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ओम शान्तिः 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 हरिः ओम्।
ఓం